ओम सर्वेभ्यः नमः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। गतपाठे अस्माभिः यद्यत् पठितं तदेकवारं स्मरामः। समासप्रकरणे स्मः। समासप्रकरणेऽपि बहुव्रीहि समासप्रकरणे स्मः। तत्र बहुव्रीहौ पुंवद्भावव्यवस्था आदौ पठिता, ततः परं प्रसङ्गवशात् तत्र तद्धितेषु प्रत्ययेषु परेषु अपि पुंवद्भावव्यवस्था अस्माभिः दृश्यमाना वर्तते। गतपाठे अस्माभिः भस्याढ्ये इति वार्तिकान्तर्गतत्वेन सपत्नी शब्दविचारः कृतः। त्रिविधः सपत्नी शब्दस्तत्र ज्ञातः। तत्र शत्रुपर्यायात् सपत्नशब्दात् ङीनि निष्पन्नस्य सपत्नी शब्दस्य अपत्यं पुमान् यः भवति सः सापत्नः भवति इति विचारः पठितः। ततः परं विवाहनिबन्धनं पतिशब्दमाश्रित्य प्रवृत्तः भवति यः स्त्रीलिङ्गः शब्दः सपत्नी इति, तस्याः सपत्न्याः अपत्यमपि सापत्नः एव भवति। तृतीयस्तत्र स्वामिपर्यायः शब्दः यः भवति पति इति, तदाश्रित्य निष्पन्नः यः सपत्नी शब्दः, तस्याः सपत्न्यास्तु अपत्यं सापत्यः भवति। तत्र युक्त्या अस्माभिः ण्य प्रत्ययस्य प्रवृत्तिः योगाद्रूढिर्वलीयसि इति कृत्वा शिवादिगणे आद्ययोः रूढयोः एव तत्र अन्तर्भावः, न तु केवल यौगिकस्य तृतीयस्यापि तत्र अन्तर्भावः इति कृत्वा तत्र तत्र अण्य प्रत्ययं प्रबाध्य अण् न प्रवर्तते तृतीयशब्दविषये इति पठितम्। ततः अग्रे अस्माभिः ठक्छसोश्च इति वार्तिकस्य आरम्भः कृतः वर्तते। तत्र च भावत्कः इति रूपस्य सिद्धिः कृता वर्तते। भावत्कः इत्यत्र अस्माभिः ज्ञातं यत् भवत् शब्दात् ठक् प्रत्ययः भवति। तत्र ठावस्थायामेव ठकष्ठावस्थायामेव पुंवत्वं भवति। भवति स्थाने भवत् इति आयाति। तत्र च इकादेशः प्राप्तः भवति, परन्तु पुंवत्वात् तत्र तान्तलक्षणः कः प्रवर्तते। तान्तलक्षणः कः केन प्रवर्तते इति चेत् इसुसुक्तान्तात् कः इत्यनेन प्रवर्तते। अतः आदिवृद्धौ भावुत् का इति स्थितिः लभ्यते। अत्रैव कश्चन विचारः उपस्थाप्यमानः वर्तते व्याख्यात्रः। पश्यन्तु, पुनरपि भावत्कः इत्यस्य सिद्धिः स्पष्टतया बुद्धौ भवतु। भवत्याः छात्राः अथवा भवत्याः एते, भवत्याः अयं किमपि कस्मिंश्चिदपि प्रसङ्गे विग्रहं प्रदर्शय भवती शब्दात् ठक् प्रत्ययः भवति भवतष्ठक्छसौ इत्यनेन सूत्रेण। तत्र ठावस्थायामेव पुंवत्वं भवति। नाम ठस्थाने इकादेशः न भवति, परन्तु ठावस्थायामेव, नाम इकादेशात् परं तत्र पुंवत्वं न भवति, परन्तु ठकः ठ इति तथैव तिष्ठति। ठावस्थायामेव तत्र पुंवत्वविधानं भवति। अतः भवत् इति लभ्यते। पुंवत्वेन भवान् इति
भवति वस्तुतः पुंलिङ्गे, परन्तु प्रक्रियावेलायां तु तस्य मूलप्रातिपदिकमेव गृह्यते भवतु इति। कुतः? सुपः लुक्त्वात्। तर्हि तत्र भवति इति इदानीं तस्य तान्तत्वम् आयाति। प्रातिपदिकस्य तु उगिदन्तत्वम् अस्ति, भवतु इति तत्र भवति। परन्तु इस् उस् उक् तान्तात् इति कथयति। किम्? इसुसुक्तान्तात् कः, अतः तेन पश्चात् कादेशः क्रियते। कादेशे सति तत्र आदिवृद्धौ च भावत् क भावत् कः इति रूपं सिद्ध्यति। तत्र कश्चन पूर्वपक्षः उपस्थाप्यते। नाम प्रकृते भस्याढे तद्धिते इत्यनेन एव सिद्धिः भवितुम् अर्हति। ठक्छसोश्च इति वार्तिकस्य अपेक्षा एव नास्ति इति पूर्वपक्षिणा उपस्थाप्यमानं वर्तते। परन्तु पूर्वपक्षिणा यः अभिप्रायः अत्र उपस्थाप्यमानः वर्तते तस्य निरासः करिष्यते। कुतः? यतः विचिन्त्य वार्तिककारेण ठक्छसोश्च इति वार्तिकम् अत्र पुंवदभावाय लिखितं वर्तते। प्रयोजनं किमपि अस्ति। भस्याढे तद्धिते इत्यनेन सिद्धिर्न भवति। परन्तु सः किं वदन्नस्ति इति एकवारं शृणुमः। न च इति कृत्वा आरम्भः क्रियमाणः वर्तते। नाम एवं न वक्तव्यम् इति। किन्न वक्तव्यम्? यत्पूर्वपक्षिणा उच्यमानं वर्तते तन्न वक्तव्यम्। तेन किम् उच्यमानं वर्तते इति चेत् कथयति अग्रे। इकादेशे सति, नाम आदौ भवति ठक् इत्यवस्थायां ठ स्थाने इकादेशे सति भवति इक भत्वात्, नाम भत्वं लभ्यते। कस्य? भवति इति शब्दस्य। भत्वं यदि लब्धन् तर्हि ठक् प्रत्ययस्तु अढः वर्तते एव, नाम ढभिन्नः अस्ति एव। अतः अग्रे कथयति भस्याढे तद्धिते इति पुंवत्वे कृते। नाम भस्याढे तद्धिते इत्यनेनैव पुंवत्वं भवति। कुतः? भत्वं लभ्यते तस्य इति कृत्वा पुंवत्वे कृते इकस्य, नाम इक यः वर्तते, इकादेशः यः कृतः वर्तते तस्य स्थानिवत्वेन ठक्त्वात्, तस्मिन् इके इकादेशे ठक् धर्मः स्थानिवत्वेन आनेयः। एवं खलु? स्थानिवत्वेन ठक् यदि आनीतः ततः किं कथयति? ठक्त्वात् इसुसुक्तान्तात् कः इति कादेशे, नाम इके इकादेशे तत्र ठक्त्वं समारोप्य अध्यारोप्य ततः इसुसुक्तान्तात् कः इत्यनेन तस्य इक इत्यस्य स्थाने क इति आदेशः भवति। कुतः? यतः स्थानिवत्वात् तस्य ठत्वं सम्पद्यते। इसुसुक्तान्तात् कः इत्यस्मै सूत्राय च ठ अपेक्षितः। स ठ स्थाने एव तत्र कादेशं करोति। तच्च तावता न सम्भवेत् यावता तत्र इकादेशे ठत्वं संक्रान्तम् अथवा अध्यारोपितं न स्यात्। अतः प्रकृतस्थानिवद्भावेन इकादेशे वयं ठक्त्वम् आरोपयामः अध्यारोपयामः, इकस्य ठक्त्वं समासाद्य ततः इसुसुक्तान्तात् कः इत्यनेन तत्र क इति प्रत्ययं क इति आदेशं कुर्मः। भावत् कः इति रूपं सिद्ध्यत्येव। कित्वाच ठकः कित्वाच आदिवृद्धौ भावत्कः इति रूपं सिद्ध्यत्येव। केन? तर्हि भस्याढे इत्यनेन पुंवत्वेनैव सर्वापि व्यवस्था जायमाना अस्ति। किं ठग्ग्रहणेन, नाम ठक्छसौश्च इति वार्तिके ठग्ग्रहणेन किं, नाम किं प्रयोजनम् अस्ति? एवमपि सिद्ध्यति खलु इति।
तत्र कथयति, तत्र उक्तमेव न च एवं वाच्यं, नाम इति वाच्यं, वाक्यस्य आरम्भः कृतः न च एवं वाच्यं, न च एवं रीत्या प्रकारान्तरेण सिद्धिं प्रदर्श्य प्रकृतवार्तिके ठग्ग्रहणं व्यर्थम् इति न वक्तव्यम् इति। एवं खलु? अस्तु, कुतः न वक्तव्यम्? तत्र कारणं दर्शयति। किं दर्शयति? इकादेशे कृते हि, नाम ठावस्थायामेव तत्र यदि अनेन वार्तिकेन पुंवत्तुं न उक्तम्, ततः पूर्वमेव तत्र इकादेशः यदि कृतः, तर्हि इकादेशे कृते हि अपि च भत्वात् तत्र कार्यसिद्धिः यदि तेन उच्यमाना स्यात्, केन भस्याढे तद्धिते, तत्र काचित् समस्या अस्ति भोः। का समस्या अस्ति? तां समस्यां शृणु। इकादेशे कृते हि मथितं पण्यम् अस्य माथितिकः इत्यत्र इव, नाम अस्मिन् प्रयोगे यथा तथा अलविधितया स्थानिवत्वाभावेन सन्निपात परिभाषया कादेशा नापत्तेः। एवं खलु भोः? प्रकृते नाम तत्र कंपैरिजन क्रियते। केन सह कंपैरिजन क्रियते? तुलना केन सह क्रियमाणा वर्तते? माथितिक इति प्रयोगेन सह तुलना क्रियमाणा वर्तते। तर्हि यथा मातिथिक इत्यत्र, तर्हि एकवारं तर्हि अस्माभिः मातिथिक इत्यत्र उच्यमानस्य विषयस्य संगतिं प्रदर्श्य सा संगतिः अथवा तत्समाधानं प्रकृते अपि अस्माभिः तस्य अनुवादः कर्तव्यः। प्रकृते अपि तस्य संगतिः प्रदर्शनीया। प्रकृते नाम भावत्कः इत्यत्र किं कथयति? मथितं पण्यम् अस्य इत्यस्मिन् अर्थे मथित शब्दात् ठक् इति प्रत्ययः भवति। समीचीनम्। ठकि सति तत्र तस्य इकादेशः भवति, कित्वात् आदिवृद्धिः भवति। माथित इका, माथित इक इत्यवस्थायां माथित इत्यस्य भसौन्यत्वात् तकारोत्तरवर्ती यः इकारः अस्ति तस्य लोपः भवति। माथित इक, माथितिक इति सिद्ध्यति। मथितं पण्यम् अस्य इत्यस्मिन् अर्थे तदस्य पण्यम् इति एकं सूत्रम् अग्रे पठिष्यते। तस्मिन् विषये तदर्थे प्रकृते ठक् वा ठञ् वा कश्चन अस्माभिः अग्रे पठिष्यते, ठगेव पठिष्यते। तर्हि इत्यत्र इव नाम तत्र यथा, तत्र किम्? अलविधितया, एवं खलु? स्थानिवत्वाभावेन, एवं खलु? तत्र अलविधिः अस्ति खलु? माथितिक इत्यत्र ठ स्थाने इकादेशः कृतः वर्तते। ठ तु तत्र ठस्य एव तत्र इक इति उक्तः वर्तते। ठ तत्र व्यञ्जनपर्यायः खलु? ठस्य एव इकादेशः क्रियते। तत्र तु अकारः उच्चारणार्थः। अतः अलविधिः तत्र वर्तते। एवं खलु? अलविधितया स्थानिवत्वाभावेन, नाम स्थानिवद्भावः एव न भवति। यथा तत्र तथा अत्रापि। क्व? भवति ठक्, पुनः इकादेशः भवति इक इति खलु? इके तत्रापि अलविधितया, नाम यथा प्रकृते तथा तद्वद् अपि उभयत्र बुद्धिः कर्तव्या। इदानीं युगपत् माथितिकः इत्यत्रापि अपि च भावत्कः इत्यत्रापि यथा प्रकृते तद्वद् तत्रापि अलविधितया, नाम अलविधिः तत्र वर्तते। अलविधौ तु स्थानिवद्भावः न भवति। स्थानिवदादेशः अनल्विधौ, एवं खलु? अतः अलविधितया तर्हि तत्र ठकः धर्मः तस्मिन् संक्रान्तः
न भवति। कस्मिन् संक्रान्तः न भवति? इकादेशे संक्रान्तः न भवति एवं खलु। अतः तत्र अलविधित्वात् ठकी इकादेशे यदि ठक् धर्मः एव न संक्रान्तः, क्व आदौ तत्र चिन्तयन्तु। भवति ठक, ठकसाने इकादेशः, तर्हि इकस्य इदानीं ठक्त्वं नास्ति। तत्र इकस्य यदि ठक्त्वं नास्ति तर्हि इसुसुक्तान्तात् कः पुंवद्भावात् परं यदि तत्र इकम् आदाय भवता भत्वेन तत्र पुंवद्भावः उच्यते, परन्तु तत्र अलविधिः अस्ति ठ इति, तत्र अल्पर्यायः, नाम तत्र ठ इति तत्र एकमेव अल्वर्ण, एकेव अल्वर्णः अस्ति ठ इति। अतः स्थानिवद्भावः न प्रवर्तते। स्थानिवद्भावः न प्रवर्तते यदि, तर्हि अस्मिन् कस्मिन् प्रकृते इकादेशे ठक् धर्मः न संभवति इति कृत्वा तत्र कादेशः कस्य स्थाने कर्तव्यः भवता? इसुसुक्तान्तात् कः इत्यनेन। सः तु ठस्य एव कादेशं वदति, इकस्य ठादेशं तु न वदति। इके च प्रकृते इदानीं स्थानिवद्भावेन, नाम स्थानिवद्भावः न भवति इति कृत्वा इके ठक् धर्मः नायाति। ठक् धर्मः यदि नायाति तर्हि तत्र इसुसुक्तान्तात् कः इत्यनेन इकस्य स्थाने क आदेशोऽपि न भवितुम् अर्हति। यतः इसुसुक्तान्तात् कः इत्यनेन तु क आदेशः केवलस्य ठस्य स्थाने एव क्रियते, ठकस्थाने एव क्रियते। प्रकृते तु स्थानिवद्भावेन इकादेशे ठत्वं नायास्यति एवं खलु। अतः तत्र ठावस्थायाम् एव तत्र पुंवत्वं वक्तव्यम्। ठावस्थायामेव पुंवत्वं यदि वक्तव्यं तत्तु भस्याढे तद्धिते इत्यनेन न सिद्ध्यति। कुतः न सिद्ध्यति? यतः ठक् न अजादिः, अजादिस्तु सः भवति इकादेशात् परम्। परन्तु इकादेशे सति इकादेशः यदि कृतः तर्हि स्थानिवत्वाभावेन इसुसुक्तान्तात् कः इत्यनेन क इति आदेशः ठ स्थाने अथवा इकस्य स्थाने न स्यात्। तन्न स्यात् यदि, तर्हि भावत् कः इति प्रयोगः न स्यात्। एषा एका समस्या अस्ति भोः इति। अपि च किं कथ्यते तत्र, माथितिकविषये अपि चिन्तनं कुर्मः। आदौ तत्र एव, नाम यथा माथितिके इत्यत्र आपत्तिः तद्वद् अत्रापि आपत्तिः प्रवर्तते इति। अतः ताम् आपत्तिम् आदौ अत्रैव सङ्गमयामः, तदा माथितिक इत्यत्रापि चिन्तनं करिष्यामः। अस्तु, पुनः उक्तं सन्निपातपरिभाषया च कादेशानापत्तेः। यद्यपि च अत्र व्याख्यायां न दृश्यते, परन्तु च इति तत्र निवेशनीयः वा इत्यस्मिन् अर्थे च इति निवेशनीयः अथवा वा इत्येव निवेशनीयः इति मम भाति संगतिं, पंक्तेः संगत्यर्थम्। यथा शेखरे अपि एषा पंक्तिः वर्तते, किञ्चित् भेदान्तरेण वर्तते सा पंक्तिः। तत्र मथितशब्दविचारः न कृतः, अन्यः अयमेव विचारः वर्तते। तत्र शेखरकारेण सन्निपातपरिभाषया च इत्यपि उक्तं वर्तते। तत्र च नाम तत्र एकं तु स्थानिवत्वाभावेन भवति, अपि च सन्निपातपरिभाषया अपि तत्र कादेशानापत्तेः, नाम कादेशस्य न आपत्तिः, नाम आपत्ति प्राप्तिर्न भवति इति, अनापत्तिर्जायते इति। तर्हि सन्निपातपरिभाषया कथम् इति चेत् सन्निपातलक्षणो विधिर्निमित्तं तद्विघातस्य इति खलु कथयामः। तर्हि तत्र सन्निपातः नाम संयोगः कयोः मध्ये, प्रकृतिप्रत्ययोः मध्ये। प्रकृतिः का भवति, अपि च प्रत्ययः कः ठक्। तर्हि अनयोः सन्निपात लक्षण विधिः नाम एतत् सन्निपातम् आदाय यः विधिः उत्पन्नः, कः विधिः? इक इति विधिः। सः अनिमित्तः भवति तद्विघातस्य, नाम तस्य विघातस्य अनिमित्तरूपः सः भवति। सन्निपातस्य विघातः कः वर्तते? भवति इति शब्दः मूलावस्थायाम् आसीत्, तस्य पुंवत्वेन भवत् इति सिद्धौ,
पुंवत्वेन भवति इति विघातः, भवति इति रूपेण विघातः, अपेक्षितः सः विघातः। अतः परन्तु तद्विघाताय सः विधिः नाम इकादेश विधिः, ठः स्थाने विहितः विधिः इकादेश विधिः, सः अनिमित्तः भवति तस्य विघाताय। अतः सन्निपात परिभाषया अपि प्रकृते पुंवद्भावः न भवति। अतः तत्र ठावस्थायामेव पुंवद्भावः वक्तव्यः इति तत्र कारणद्वयम् उच्यते। इदानीम् आगच्छन्तु अत्र माथितिक इत्यत्र किम् उच्यमानं वर्तते इति चेत् तत्र पश्यन्तु, माथित इक इति स्थितौ तत्र इके यदि स्थानिवद्भावेन ठधर्मः यदि आयातः तर्हि तस्य अजादित्वं कथम् खलु? अजादित्वं तु न स्यात्, परन्तु तस्य ठादित्वं स्यात्। ठादित्वात् माथित इत्यस्य भसंज्ञा न स्यात्। भसंज्ञा यदि न स्यात् तर्हि तकारोत्तरवर्ती यः अकारः वर्तते तस्य लोपः न स्यात्। तस्य लोपः न स्यात् तर्हि माथित इक इति गुणे सति माथितेक इति अनिष्टः प्रयोगः स्यात्। अपेक्षितस्तु कः? माथितिक इति प्रयोगः अपेक्षितः स्यात्, एवं खलु? अतः तत्र स्थानिवद्भाव एव न भवति भोः। इके तत्र ठ इति ठस्य धर्मः एव न प्रवर्तते। ठस्य धर्मः एव न प्रवर्तते तर्हि इके परतः तत्र भत्वाय क्लेशः एव नास्ति। भत्वाय क्लेशः एव यदि नास्ति तर्हि तकारोत्तरवर्ती अकारस्य लोपः भवति इति। अपि च स्थानिवद्भाव परिभाषामपि अत्र यदि अप्लाई कुर्मः तदा सन्निपातलक्षणो विधिर्निमित्तं तद्विघातस्य एव। तर्हि तत्र मथित इति शब्दात् यः ठक् विहितः, मथित अपि च ठक् अनयोः सन्निपातेन यः उत्पन्नः इकादेशः सः अनिमित्तं भवेत् तद्विघातस्य। माथित इति शब्दस्य विघातस्य। माथित इति शब्दस्य विघातः कः अस्ति? तत्र माथित इक इत्यवस्थायां माथित इत्यत्र विद्यमानस्य तकारोत्तरवर्ती अकारस्य लोपरूपिणः विघातस्य कृते तद् अनिमित्तरूपः स्यात्। तर्हि अनिमित्तरूपः यदि सः स्यात् तर्हि तु माथितिक इति प्रयोगः एव न स्यात् भोः। अतः यथा तत्र स्थानिवद्भावेन ठ स्थाने इकादेशः न भवति, इके ठक् धर्मः संक्रान्तः न भवति, अपि च सन्निपात परिभाषया अव्यवस्था च जायते यदि आदौ वयम् इकादेशं कुर्मः, तद्वद् एव प्रकृते अपि आदौ इकादेशः यदि क्रियेत तर्हि तत्र स्थानिवत्वादि प्रसंगवशात्, स्थानिवत्वस्य अभावादि प्रसंगवशात् सन्निपात परिभाषायाः च प्रवृत्तेः तत्र पुंवद्भावः तत्र कादेशः इसुक्तान्तात् कः इत्यनेन कादेशः भावत् कः इत्यादौ न स्यात्। अतः ठावस्थायामेव तत्र पुंवत्वं वक्तव्यम्। तच्च पुंवत्वं भस्याढे तद्धिते इत्यनेन वार्तिकेन न भवति। तत्पुंवत्वं कर्तुं तर्हि ठच्छसोश्च इति वार्तिके ठग्ग्रहणम् आवश्यकम्। अतः कथयति अग्रे व्याख्याता अतष्ठग्रहणम्। अतः विचिन्त्य वार्तिककारेण एतं समग्रम् अपि विचारं वार्तिककारः कृतवान्। अतः ततः परं सः ठक्चसोश्च इत्यत्र ठग्ग्रहणं कृतवान्। तच्च ठग्ग्रहणं नितान्तं प्रयोजनयुक्तम् अस्ति। अतः भवान् ऋषिवचने सन्देहम् अकुर्वन् अत्र एवं रीत्या तत्त्वं जानातु, समग्रं तस्य अभिप्रायं विज्ञाय ठग्ग्रहणस्य चारितार्थ्यं भवान् अवगच्छतु इति एतावान् विचारः अस्माभिः अवगन्तुं शक्यते यदि अस्माकं गतप्रकरणेषु स्थानिवद्भाव विचारस्य तत्र बुद्धौ दृढता परिपक्वता वा वर्तते। अपि च तत्र शब्दाधिकार प्रकरणे रामाय इति रूपसाधनवेलायां
पठिता सन्निपात परिभाषा सन्निपात लक्षणं विधिनिमित्तो तद्विघातस्य इति च व्यवस्था यदि अस्माकं बुद्धौ सुष्ठु वर्तते तर्हि अत्रत्यस्य विचारस्य अवगमने क्लेश एव नास्ति। यदि क्लेशः भवति तर्हि पुनः तत्तत् प्रकरणं गत्वा आदौ तत्तद् विषयं स्पष्टीकृत्य पुनः अत्र विचारः कर्तव्यः, तेन निश्चयेन विषयः स्पष्टतां याति इत्यर्थः भवतु। एवञ्च रूपं भवति भावत्कः भावत्काः छात्राः इति खलु। भवतः छात्राः चेत् तत्र इदमेव भवति, भावत्कः इत्येव भवति। भवत्याः छात्राश्चेत् तर्हि भावत्क इति शब्दात् टापि सति भावत्का इति प्रयोगः सिद्धः भवति इत्यर्थः। एवं किल। अस्तु, अग्रे किं कथयति तत् पश्यामः। भवती शब्दात् शसि शसि न छसि छस् प्रत्यय परतः इदानीं साधयति। तत्र कथयति भवती शब्दात् छसि तु नाम छस् प्रत्यये परतस्तु। अत्रापि तादृश एव विचारः अस्ति। यथा छसि इत्यस्य स्थाने ईय इति आदेशं कुर्मः तर्हि छावस्थायामेव तत्र पुंवद्भावः वा अथवा ईयदेशानन्तरं पुंवद्भावः वा। ईयादेशः यदि कृतः तर्हि तु तेनैव सिद्ध्यति भवतष्ठक् छसौ च, परन्तु प्रकृतेपि प्रक्रिया एकवारं सम्यक् श्रोतव्या, स्पष्टः भवति विषयः। नाम भस्याढे तद्धिते इत्यनेन न प्राप्नोति, अयमेव इदमेव वार्तिकमपेक्षितं, ठक् छसोश्च इत्येव वार्तिकमपेक्षितम्। तर्हि तत्र किं कथयति, भवती शब्दात् छसि ठक् परतः उदाहरणं दृष्टं भावत्कः। इदानीं छस् परतः उदाहरणं द्रष्टव्यं वर्तते, छसि परतः उदाहरणं द्रष्टव्यं वर्तते, तद्विषये कथ्यमानं वर्तते। भवती शब्दात् छसि तु नाम भवती इत्यस्मात् शब्दात् छस् प्रत्ययः केन तेन एव केन भवतष्ठक् छसौ इत्यनेन समानय अर्थे एव छस् प्रत्ययः। छसः छ अवशिष्यते, किमायातं भवती छ इति। छसि तु सिति च इति एकं सूत्रं वर्तते। सिति परतः, सिति प्रत्ययः यदा परे भवति, सित् स्वादिः कश्चन परे यदि भवति प्रत्ययः अथवा यः कोऽपि सित् प्रत्ययः परतः भवति, तदा ततः पूर्वं विद्यमानस्य प्रातिपदिकस्य भसौञ्जा भवति इति तेन सूत्रेण उच्यते। प्राक्तनप्रकरणेषु अस्माभिः प्रकरणेषु अपि इदं सूत्रं तत्तद् सन्दर्भेषु विचारितं वर्तते। अस्तु, सिति च इति पदत्वेन तेन पदत्वं भवति। कस्य? भवती इत्यस्य पदसंज्ञा लभ्यते। चत्वारि सूत्राणि आहत्य पदसंज्ञा विधायकानि सन्ति खलु अष्टाध्यायीक्रमे। तत्र सिति च इत्यपि वर्तते, अतः प्रकृते पदत्वं भवति। पदत्वेन तत्पदत्वं विशिष्य कुतः विहितं? भत्वस्य बाधात्, भत्वस्य बाधनाय। अतः भसंज्ञा न भवति। तत्र आदौ ईयादेशः कृतश्चेदपि भसंज्ञा न भवति। कुतः? ईयादेशे सति तत्र छधर्मस्य ईयादेशे संक्रान्तत्वात् तत्र किमिति चेत् सित्वात् सित्वात् तत्र पदत्वं भजते। किं? भवति इति। अतः प्रकृते भत्वस्य बाधः भवति, भसंज्ञायाः बाधः भवति। भसंज्ञा एव यदि न स्थिता कस्य? भवति इति शब्दस्य, तर्हि भस्याढे तद्धिते इत्यस्य प्रवृत्तिः न भवितुम् अर्हति। अतः एव कथयति अग्रे किं? भस्याढे तद्धिते इति अप्राप्ते पुंवत्वे अनेन पुंवत्वम् खलु अप्राप्तने तेन पुंवत्वम् अप्राप्तं भवति। अतः अनेन केन? ठक् छसोश्च इत्यनेन पुंवत्वं भवति। पुंवत्वे सति भवत् ईय, तत्र जष्ट्वं तकारस्य स्थाने दकारः भवति। भवद् ईय, भवदीय स्त्रीलिङ्गे प्रथमा बहुवचने भवदीयाः इमे छात्राः भवन्ति। नाम भवत्याः इमे छात्राः, भवदीयाः इमे छात्राः।
भवत्याः इमानि मित्राणि भवदीयानि इमानि मित्राणि, भवत्याः एषा भूमिः भवदीया एषा भूमिः, अथवा किमपि यथा विशेष्यं तत्र भवति तदनुगुणं तद्धितान्तानाम् एतेषाम् अपि लिङ्गं ज्ञातव्यम् इत्यर्थः। एवं किल? तर्हि भवतष्ठच्छसोश्च इत्यस्मिन् वार्तिके अपि च अस्य वार्तिकस्य उदाहरणयोः एतावान् विचारः कश्चन विहितः वर्तते। अस्तु, तत्र अग्रे कथयति। कश्चन विचारः प्राप्य अग्रे आरभ्यमाणः वर्तते। ठक्ठसोश्च इति वार्तिकसम्बद्धः एव विचारः अग्रे क्रियमाणः वर्तते। कः असौ विचारः इति चेत् तत्रोच्यते एकतद्धिते चेति किमुक्तं मूले। एतद् वार्तिकं, किं वार्तिकं मूलं पश्यन्तु। ठक्छसोश्च इति एतद् वार्तिकम् एकतद्धिते च इति सूत्रं च। एकतद्धिते च इति सूत्रं षष्ठाध्यायस्य तृतीयपादस्य द्विषष्टितमं सूत्रं भवति खलु। इदं च सूत्रम् अस्माभिः अग्रिमप्रकरणेषु तत्र समासाश्रय विधिप्रकरणे वयं पठिष्यामः। तत्र एकक्षीरम् एकरूप्यम् इत्यादीनि रूपाणि पठिष्यन्ते तस्य सूत्रस्य। परन्तु सद्यः तत्सदृशः कश्चन विचारः वर्तते इति कृत्वा अत्र कश्चन तत्सम्बद्धः विचारः उपस्थाप्यमानः वर्तते। नाम किं कथयति? ठक्छसो नाम इदं वार्तिकं नाम एतद् किं ठक्छसोश्च इत्येतद् वार्तिकम् अपि च एकतद्धिते च इति सूत्रं च एतद्द्वयं च न कर्तव्यम् इति उच्यते। नाम अनयोः अपेक्षा एव नास्ति भोः। एतत् सूत्रद्वयं न कर्तव्यम् तदेव कथयति व्याख्याता कथयति। एकशब्दस्य नाम एक तत्र ठक्छसोश्च इत्यस्य अर्थस्तु अस्माभिः ज्ञायते। इदानीम् एकतद्धिते च इति सूत्रं किं वदति तद् यद्यपि पठिष्यते परन्तु तस्य अर्थः अत्रैव उच्यमानः वर्तते। किं कथयति? एकशब्दस्य तद्धिते उत्तरपदे च परत उत्तरपदे च परे खलु। तद्धित प्रत्ययः कश्चन परे भवति तदा अथवा उत्तरपदं किमपि परे भवति तदा उत्तरपदे च परे ह्रस्वः स्यात् इति तदर्थः। नाम एकशब्दस्य ह्रस्व विधानं तेन क्रियते इति। उदाहरणम् अवगच्छामः तस्य सूत्रस्य। यतः प्रकृते क्रियमाणः विचारः तदैव स्पष्टः भविष्यति यदि तस्य सूत्रस्यापि काचित् पृष्ठभूमिः अस्माभिः ज्ञाता स्यात्। किमुदाहरणम् इति चेत् एकस्याः भावः एकत्वम् एकता। तत्र एकस्याः भावः तत्र मूलप्रातिपदिकम् एका इति भवति खलु स्त्रीलिङ्गे। तस्य षष्ठी विभक्तेः एकवचने एकस्याः इति भवति। अतः तत्र एका इति शब्दात् तद्धितप्रत्ययः क्रियते त्वा। अतः तद्धिते त्वे इति प्रत्यये परतः तत्र अनेन सूत्रेण किम् एकतद्धिते च अनेन सूत्रेण ह्रस्वः क्रियते। नाम एका इति शब्दस्य स्थाने ह्रस्वः आयाति। तच्च अन्त्यस्य आकारस्य स्थाने भवति एक इति भवति। अतः एकत्वं मेलनेन एकत्वम् इति भवति। एकस्य भावः तु एकत्वं भवत्येव परन्तु एकस्याः अपि भावः एकात्वम् इति न भवति अपितु एकत्वम् इत्येव भवति। एकतद्धिते च इत्यनेन तत्र ह्रस्वः क्रियते। अतः उत्तरपदे च परतः इत्युक्तं खलु। तद्धितपरकत्वस्य तद्धितपरकत्वे सति ह्रस्वस्य उदाहरणं दृष्टम्। इदानीम् उत्तरपदे परतः ह्रस्वविधानं यद्वर्तते तस्य उदाहरणं ददाति। किम्? एकस्याः शाटी
एकस्याः शाटि एकशाटी इति। तर्हि तत्रापि उत्तरपदं परे अस्ति किं, शाटि इति अस्ति। अतः एका शाटि इत्यवस्थायाम् एवं खलु, तत्र एका इत्यस्य स्थाने ह्रस्वः भवति, एक इति श्रूयते, अतः एकशाटी इति प्रयोगः भवति इति सूत्रस्य उदाहरणं, सूत्रस्य अर्थः तस्य उदाहरणं च। तदिदन्न कर्तव्यम्, अपेक्षा नास्ति, एतत् सूत्रं नास्ति यदि, तर्हि अपि एकत्वम्, एकता, एकशाटी इति प्रयोगाः सिद्ध्यन्ति। अपि च ठक्छसोश्च इति सूत्रं न कृतं चेदपि तत्र भावत्काः, भवदीयाः इत्यत्रापि पुंवत्वं सिद्ध्यति। तत् कथं, केन, तदुच्यते अग्रे। किम्, वृत्तिमात्र इति मूले किमुक्तं, सर्वनाम्नो वृत्तिमात्रे पुंवद्भावः इति भाष्यकारेष्ट्या गतार्थत्वात्। भवन्तस्तावत् स्मरेयुः तत्पुरुषप्रकरणे अस्माभिः तद्धितार्थोत्तरपदसमाहारे च इत्यत्र आपरशालः इति प्रयोगस्य निर्माणवेलायां तत्र अपरस्यां शालायां भवः आपरशालः इति तत्र प्रयोगः खलु निर्मितः तद्धितार्थे, तत्र समास विधान संदर्भे। तत्र अपरा इति पूर्वं पदं भवति, तस्य सर्वनाम्नो वृत्तिमात्रे पुंवद्भावः, अपरशब्दः तत्र अपराशब्दः तत्र सर्वनामत्वं भजति इति कृत्वा तत्र वृत्तिमात्रे, नाम तत्र वृत्तिः का, समासवृत्तिः आसीत् इति कृत्वा वृत्तिमात्रत्वादेव तत्र सर्वनाम्नो वृत्तिमात्रे पुंवद्भावः इत्यनेन वार्तिकेन अस्माभिः तत्र पुंवत्व अपरा इत्यस्य पुंवत्वेन अपर इति कृतः, ततः आदिवृद्ध्यादिकं विधाय आपरशालः इति प्रयोगः तत्र साधितः आसीत्। यदि तद्विधानं न स्यात् तर्हि आपराशालः इति अनिष्टप्रयोगः स्यात्। अतः तत्र तद्वार्तिकम् अस्माभिः पठितं वर्तते, तद् अस्माकं बुद्धौ स्यात् इति अहं चिन्तयामि। अतः प्रकृते तस्य पुनर्व्याख्यानस्य अपेक्षा नास्ति, अथवा व्याख्यानाय तत्र क्लेशः नास्ति, सामान्यः एव अर्थः तत्र वर्तते, एवं खलु। भवतु, किं कथयति, पुंवद्भावः सर्वनाम्नो वृत्तिमात्रे पुंवद्भावः इति भाष्यकारेष्ट्या गतार्थत्वात् इति, एवं खलु। किं कथयति, कृत्तद्धितादयो वृत्तयः, व्याकरणे पञ्चवृत्तयः खलु गृह्यन्ते, वयं जानीमः। कृत्तद्धितसमासैकशेषसनाद्यन्तधातुरूपाः पञ्चवृत्तयः भवन्ति। मात्रशब्दः कार्त्स्ने, सर्वनाम्नो वृत्तिमात्रे कार्त्स्ने नाम समग्रार्थे एताः वृत्तयः गृह्यन्ते, समग्राः वृत्तयः तत्र गृह्यन्ते। स्त्रियाः पुंवद्भाषिपुंसकादनं समानाधिकरणे स्त्रियां पूर्णे प्रियादिषु इत्यादि सूत्रगत निमित्ताभावेऽपि भवति। नाम सर्वनाम्नो वृत्ति मात्रे पुंवद्भावः, यदि सर्वनाम्नः पुंवद्भावः क्वचित् स्त्रीलिङ्गे विद्यमानस्य सर्वनाम्नः शब्दस्य पुंवद्भावः यदि क्वचित् वक्तव्यः, तर्हि तत्र स्त्रियाः पुंवद्भाषते इत्यादि इति सूत्रस्य यदि प्रवृत्तिः न भवति, नाम इति सूत्रगत निमित्तस्य अभावः अपि यदि भवति, तदापि तत्र पुंवद्भावः भवति। यथा आपरशालः इत्यत्र स्त्रियाः पुंवद्भाषते इत्यस्य निमित्तानि एव न सन्ति, खलु। अतः तत्र एतेन पुंवद्भावः क्रियते, एतेन वार्तिकेन तत्र पुंवद्भावः क्रियते। किमुक्तवान्, भाष्यकारेष्ट्या गतार्थत्वात् इति। नाम भाष्यकार वचनेन इति यावत् भाष्यकारस्य तथा इष्टिः वर्तते, सः तथा इच्छति शब्दानाम् अन्वाख्यानाय, सः विचिन्त्य एतं नियमम् उक्तवान् अस्ति, विचिन्त्य एतं नियमं कृतवान् अस्ति। कथयति, इदञ्च दक्षिणोत्तराभ्यामतसुच इति एकं सूत्रं वर्तते। इति सूत्रे भाष्ये स्पष्टम् इति, तस्मिन् सूत्रे भाष्ये एषः विषयः तत्र स्पष्टः वर्तते। सर्वनाम्नः वृत्तिमात्रे पुंवद्भावः इत्यादिः। अस्तु,
गतार्थत्वात् इति कथयति, नाम निमित्तप्रयोजनकत्वे इति भावः, एवं खलु। नाम निवृत्तप्रयोजनकत्वे इति भावः, नाम तेनैव तत्र गतार्थत्वं भवति, तेनैव तत्र किं भावत्काः भवदीयाः इत्यादिषु पश्यन्तु, तत्र भवत्शब्दः सर्वनामशब्दः अस्ति, वृत्तिः वर्तते तद्धितवृत्तिः, अनेन वार्तिकेन तूष्णीं तत्र पुंवद्भावः वक्तव्यः, नापेक्षितं ठक्छसोश्च इति वार्तिकं, न चापेक्षितं तत्र महत्शीर्षासनम्, यदस्माभिः स्थानिवद्भावादिषु पूर्वं प्रतिपादितम्। अस्तु, अतः निवृत्तप्रयोजनकत्वे इति भावः, नाम तत्र अनयोः तत्र प्रयोजनं निवृत्तं भवति, कयोः ठक्छसोश्च अपि च एकतद्धिते च इत्यस्य। तत् कथयति, एतत् प्रयोजनस्य सर्वनाम्नः इति वचनेन एव सिद्धत्वादिति यावत्, यद्यद् भवद्भिः ठक्छसोश्च इति सूत्रं यत्प्रयोजनाय आरब्धम्, अपि च एकत्वम्, एकता, एकशाटी इत्यादिषु पुंवद्भाव इत्यादिषु ह्रस्वलाभाय यच्च ह्रस्वलाभः ह्रस्वः तत्र प्रयोजनम् इति कृत्वा तदर्थं तत्र एकतद्धिते च इति सूत्रं यदारब्धम्, तद् अनेनैव सिद्ध्यति सर्वनाम्नः वृत्तिमात्रे पुंवद्भावः। कुतः एकशब्दोऽपि तत्र सर्वनामशब्दः अस्ति एव, अतः एतेनैव तत्र पुंवद्भावः सिद्ध्यति इत्यर्थः। अतः ठक्छसोश्च एकतद्धिते च इत्यनयोः अनपेक्षाम् उक्त्वा, यद्यपि अग्रे एकतद्धिते च इत्यस्य अपेक्षा प्रतिपादयिष्यते नागेशेन, तद् अग्रे आगमिष्यति, अचिरेण आगमिष्यति, तद् वयं पश्चादेव पठिष्यामः, तद् भवतां संज्ञानाय सद्यः उक्तम्। ठक्छसोश्च इत्यस्य तु तत्र प्रवृत्तिः तस्य तेन क्रियमाणं कार्यं तु सर्वनाम्नः वृत्तिमात्रे पुंवद्भावः इत्यनेन निश्चयेन साधयितुं शक्यते इति तु अस्ति एव। एकतद्धिते च इत्यस्य अपेक्षा अग्रे प्रतिपादयिष्यते। भवतु, सद्यः दीक्षितमतानुसारं तस्य अपेक्षा नास्ति, सर्वनाम्नः वृत्तिमात्रे पुंवद्भावः इत्यनेन एव एकस्याः भावः इत्यादिषु तत्र पुंवत्वेन एव एकशब्दः लभ्यते, एकस्याः शाटि इत्यत्र पुंवत्वेनैव एकशब्दः लभ्यते, एकत्वम्, एकता, एकशाटि इत्यादीनि रूपाणि अथवा इत्यादयः प्रयोगाः सिद्ध्यन्ति इति दीक्षितमतम्। अस्तु, इदानीं तत्र अन्यानि अपि कानिचन उदाहरणानि यच्छन् वर्तते, कस्य सर्वनाम्नो वृत्तिमात्रे पुंवद्भावः इत्यस्य। यद्यपि अस्माभिः आपरशालः इत्यत्रापि एकम् उदाहरणं दृष्टम् अस्ति, तदपि अस्माकं बुद्धौ अस्ति एव, परन्तु अन्यानि अपि उदाहरणानि सः यच्छन्नस्ति ग्रन्थकारः। किं कथयति अग्रे, सर्वनाम्नः वृत्तिमात्रे इत्यस्य तद्धितवृत्तौ उदाहरति। तद्धितवृत्तौ किमस्ति, सर्वमयः, मूले उक्तं सर्वमयः इति। कः अर्थः, सर्वस्याः आगतः इत्यर्थः। कस्य, सर्वमयः इत्यस्य। कुतः, तत आगतः इत्यधिकारे, क्व अग्रे तद्धितेषु पठिष्यते अस्माभिः तत्रैव, तत आगतः इत्यधिकारे मयट् च इति मयट्, मयटः मय इति अवशिष्यते, सर्वस्याः आगतः इति खलु विग्रहः कृतः, अतः स्थितिका लभ्यते सर्वामय। सर्वामय इत्यवस्थायां सर्वनाम्नः वृत्तिमात्रे पुंवद्भावः इत्यनेन पुंवद्भावः भवति, सर्वास्थाने सर्व इति भवति, अतः सर्वमयः इत्येव भवति। सर्वस्याः पुरः आगतः, पुः शब्दः स्त्रीलिङ्गे इति वा किमपि तत्र अध्याहर्तुं शक्यते, अथवा सर्वस्याः दिशः आगतः, किमपि तत्र विशेष्यपदं स्त्रीलिङ्गे अध्याहृत्य प्रयोगस्य संगतिः ज्ञातव्या। तर्हि सर्वस्याः दिशः आगतः, पञ्चमी अस्ति, सर्वस्याः दिशः आगतः यः सः सर्वमयः भवति, न तु सर्वामयः भवति इत्यर्थः। एवं किल।
अग्रे कथयति चिन्मय इत्यादिवत् अत्यंत स्वार्थिको वा मयट। स्वार्थे अत्यंत स्वार्थ नाम स्वस्य अर्थे अपि मयट प्रत्ययः भवितुम् अर्हति। ततः आगतः इत्यस्मिन् अर्थे तु भवत्येव, परन्तु अत्यंत स्वार्थे नाम स्वस्य अर्थे नाम शब्दस्य यः स्वकीयः अर्थः वर्तते तस्मिन् अर्थे अपि मयट प्रत्ययः भवति। अत्यंत स्वार्थे अपि मयट प्रत्ययः भवति। तच्च केन भवति कथं भवति इति सर्वं वयम् अग्रे तद्धितप्रकरणे पठिष्यामः। अतः चिन्मये शब्दे तत्र मयट शब्दः स्वार्थे नाम चित् शब्दस्य यः अर्थः तदर्थे एव विहितः वर्तते, अत्यंत स्वार्थे विहितः वर्तते। तद्वत् प्रकृतेपि सर्वा इति शब्दात् अत्यंत स्वार्थे मयटी सत्यपि तत्र पुंवदभावे सर्वमय इत्येव प्रयोगः भवति। स्वार्थिकमयट् च तद् प्रकरणेषु स्फुटः भविष्यति। भवतु तत्र अग्रे उदाहरति किं कथयति अथ सनाद्यन्त एतावता अस्माभिः तद्धितवृत्तौ सर्वनाम्नः पुंवदभावस्य उदाहरणं दृष्टं किं सर्वमयः। इदानीम् अग्रे सनाद्यन्तधातुवृत्तिः अपि अस्ति खलु एका वृत्तिः पञ्च व्याकरणस्य पञ्चसु वृत्तिषु अन्यतमा। अतः सनाद्यन्तधातुवृत्तौ उदाहरति किं सर्वकाम्यति इति। तत्र सर्वाम् आत्मनः इच्छति इत्यर्थः कस्य सर्वकाम्यति इत्यस्य। सर्वामपि सर्वां यां कामपि सा सर्वा का इति प्रसंगानुरोधेन ज्ञातव्या अस्तु। तत्र अस्मिन् अर्थे सूत्रमेकं भवति काम्यच्च पठिष्यते अग्रे इति सर्वा शब्दात् काम्यच्च प्रत्ययः सर्वा काम्या इति स्थितिः जायते। तत्र सर्वा काम्यच् इति प्रत्ययः यः अस्ति सः सनादि प्रत्ययः वर्तते। अतः सनाद्यन्त धातुवृत्तित्वम् अत्र संगच्छते खलु। अतः सनाद्यन्त धातुवृत्ति गम्यमाने तत्र काम्यचिति सनादिषु कथमन्तर्भवति क्वान्तर्भवति इति सर्वमपि अग्रे अस्माभिः पठिष्यते अग्रिमेषु प्रकरणेषु सन्नन्त प्रक्रियायाम् अथवा तत्र अग्रिमासु प्रक्रियासु अस्माभिः पठिष्यते। सनाद्यन्त धातु प्रक्रिया यदा आगमिष्यति तिङन्ताधिकारं पठित्वा तत्र स्पष्टः भविष्यति सः विषयः। परन्तु काम्यचिति सनादिः वर्तते इति सद्यः बुद्धौ स्थापयन्तु। सनादिप्रत्ययाः केचन वर्तन्ते पठिताः वर्तन्ते तेषु अयमपि अन्तर्भवति इत्यर्थः। अतः अयं सनादिः वर्तते। अतः सनाद्यन्त धातुरूपा वृत्तिः प्रकृते वर्तते। अतः सा वृत्तिः अत्र वर्तते कृत्वा सर्वनाम्नः वृत्तिमात्रे पुंवदभावः वक्तव्यः इत्यनेन वार्तिकेन सर्वा इति शब्दस्य सर्वरूपेण पुंवदभावत्वेन सर्व इति रूपेण श्रवणं भवति। अतः सर्वकाम्य इति लभ्यते। ततः सर्वकाम्य इत्यत्र सनाद्यन्ताधातवः इत्यनेन तस्य धातुसंज्ञा भवति। सर्वकाम्य इति धातुः लभ्यते। तस्मात् धातोः कथयति अग्रे लडादि धातुत्वा लडादि लडादयः भवन्ति इत्यर्थः एवं खलु। अतः तत्र सर्वकाम्य लट् लटः तिप् सर्वकाम्य तिप् शप् तत्र पररूपादिकं कृत्वा सर्वकाम्यति इति रूपं सिद्ध्यति इत्यर्थः। सर्वाम् आत्मनः इच्छति सर्वम् आत्मनः इच्छति तत्तु सर्वकाम्यति भवत्येव, परन्तु सर्वाम् आत्मनः इच्छति तदपि सर्वकाम्यति इत्येव भवति। कुतः पुंवद्भावत्वात् इति कथयति। मयट् काम्यचोः त्रतसौ इत्यादि परिगणितेषु अनन्तर्भावात् मयट् इति यः प्रत्ययः सः प्रत्ययः तत्र पूर्वं तसिलादिषु न परिगणितः। अपि च त्रतसौ इत्यादि यद् वार्तिक विधानम् आरब्धं वर्तते तद्धित प्रत्ययानां यत् परिगणनं कृतं वर्तते तत्र न तु मयटः परिगणनं क्वापि दृश्यते
अपि च न च काम्यचः क्वापि परिगणनं दृश्यते। यद्यपि काम्यच इति तद्धितप्रत्ययः नास्ति, स तु कृतप्रत्ययः वर्तते, न कृतप्रत्ययोऽपि नास्ति, पूर्वमेव पठितः वर्तते। तृतीयाध्यायस्य प्रथमपादस्य नवमं तत् सूत्रं भवति। सुबन्तात् कर्मणः आत्मेच्छायां काम्यच प्रत्ययः भवति इति तस्य अर्थः भवतु। तथापि तस्य प्रकृते परिगणनं न दृश्यते। नाम वार्तिकानि यानि पूर्वं पठितानि, किं त्रतसौ जर किं तत्र अन्यानि अपि पठितानि खलु, चरड्जातीयरौ कल्पदेशीयरौ इत्यादिषु परिगणनं न कृतं वर्तते। न मयटः न च काम्यचः। अतः त्रतसौ इत्यादि परिगणितेषु अनन्तर्भावात्, तेषु तद् तस्य अन्तर्भावः नास्ति। तसिलादिष्विति, नाम तसिलादिष्वा कृत्वसुचः इति पुंवत्वम् अत्र न स्यादिति भावः। नाम तेन प्रकृते पुंवत्वं न भवति। क्व सर्वमय अपि च सर्वस्याः आगतः इत्यत्र, अथवा सर्वाम् आत्मनः इच्छति इत्यत्र च पुंवत्वं न भवति। अतः सर्वनाम्नो वृत्तिमात्रे पुंवद्भावः इत्यस्य प्रकृतप्रयोगयोः चारितार्थ्यम् अवगन्तव्यम्। अपि च अपरशालः इत्यादिषु तु आपरशालः इत्यादिषु तु अस्माभिः पूर्वम् अपि चारितार्थ्यं दृष्टम् एव। तर्हि चारितार्थ्यस्थलानि अथवा अस्य वार्तिकस्य प्रयोजनस्थलम् अपि प्रदर्शितवान्। अपि च ठच्छसोश्च एकतद्धिते च इति सूत्रयोः कार्यमपि अनेनैव सिद्ध्यति। अतः तयोः अपेक्षा एव नास्ति इत्यपि उक्तवान् इति अग्रे कथयति। तद्धितवृत्तौ उदाहरणान्तरम् आह। तर्हि एतावता अस्माभिः तत्र आदौ तद्धितवृत्तौ एकम् उदाहरणं सर्वमयः इति दृष्टम्, अपरः तत्र सनाद्यन्तधातुवृत्तौ सर्वकाम्यति इति उदाहरणं दृष्टम्। इदानीं तत्र तद्धितवृत्तौ अन्यदपि एकम् उदाहरणम् उच्यमानं वर्तते। किम्? तत्र उदाहरणमस्ति सर्वकभार्यः इति। तत्र कथं विग्रहः क्रियते? सर्विका भार्या यस्य सः सर्वकभार्यः। कथयति? समासवृत्तिरेवैष। तद्धितवृत्तौ उदाहरणमान्तरमाह। किं? सर्वकभार्यः इति। अग्रे कथयति समासवृत्तिः एव एषा। नाम अत्र समासवृत्तिः एव अस्ति। अस्तु, समासवृत्तिः तु अस्ति एव, परन्तु तत्र तर्हि किमर्थं तद्धितवृत्तौ इति कथयति? तद्धितवृत्तौ उदाहरणान्तरमाह इति कुतः कथयति चेत् सोऽपि विषयः स्पष्टः भविष्यति। नाम प्रकृते तद्धितवृत्तिरपि अस्ति, समासवृत्तिस्तु अस्ति एव। क्व? सर्वकभार्यः इत्यत्र कथं विग्रहः क्रियते? सर्विका भार्या यस्य सः सर्वकभार्यः इति। तत्र पश्यन्तु, तद्धितवृत्तिः कथम् इति चेत् तत्र सर्वशब्दः अस्ति, सत्यम् अस्ति। सर्वशब्दस्य अकचप्रत्ययः विहितः वर्तते। केन? अव्ययसर्वनाम्नाम् अकच् प्राक्टेः इति खलु। अकच् इति कश्चन प्रत्ययः, परन्तु तत्प्रत्ययविषये तत्र प्रत्ययः परश्च इति नियमः नोपतिष्ठते। कुतः? तत्र विशेषव्यवस्था बलात् प्राक्टेः, टेः पूर्वमेव सः तिष्ठति, सः प्रत्ययः तादृशः। तच्च अस्माभिः असकृत प्राक्तन प्रकरणेषु, स्त्री प्रत्यय प्रकरणे वा संधि प्रकरणे, तत्र शब्दाधिकार प्रकरणे वा सर्वादिगण पठन समये वा अकच् प्रत्यय विधायकस्य सूत्रस्य विषये विस्तरेण पूर्वं पठितं वर्तते। अव्ययेषु अव्ययानां प्रसंगे वा। अतः प्रकृते
तद्धित प्रत्ययः विहितः, अतः तद्धित वृत्तिरपि प्रकृते अस्ति इति कृत्वा उक्तवान् व्याख्याता। किं तद्धित वृत्तौ उदाहरणान्तरम् आह इति। अपि च समासः अपि अत्र अस्ति एव। किं सर्विका भार्या यस्य इति बहुव्रीहि समासोऽपि क्रियते, अतः समासवृत्तिरपि अत्र अस्ति एव। तत्र कथयति अग्रे समासवृत्तिरैव एषा, नाम एषा समासवृत्तिः एव अस्ति वस्तुतः। तर्हि प्रकृते तद्धितवृत्तिः आश्रिता वा अथवा समासवृत्तिः वा आश्रिता, तत्र सर्वनाम्नः तत्र सर्विका इति शब्दस्य पुंवदभावः भवति। सर्विका इति तत्र सर्वक इति नाम तत्र पुंवदभावे सति तत्र टाप् न भवति, टापः निवृत्तिः भवति, नाम स्त्रीत्वं न भवति। पुंवद्भावे सति स्त्रीत्वं न भवति। स्त्रीत्वं यदि नास्ति तर्हि स्त्रीप्रत्ययनिमित्ती कृत्य आगतः टाप् इति प्रत्ययोऽपि न भवति। स्त्रीप्रत्ययनिमित्तीकृत्य यः टाप् इति प्रत्ययः अस्ति स एव नास्ति तर्हि प्रत्ययस्थात् कात् पूर्वस्यात् इदाप्यसुपः इत्यनेन इत्वमपि न भवति इत्यर्थः। अतः सर्वक इति शब्दः तत्र श्रूयते। किञ्च सर्विका शब्दस्तु न सर्वनामशब्दः इति तु संशयः न कर्तव्यः। कुतः नाम सर्वादिगणे तु सर्वशब्दः एव पठितः, लिङ्गविशिष्टपरिभाषया तत्र अधिकाधिकं सर्वा इति शब्दः गृहीतुं शक्यते। सर्विका इति शब्दः कुतः अकच् सहितः इति चेत् तन्मध्यपतितस्तद्ग्रहणेन गृह्यते इति न्यायेन। सर्वशब्दस्य मध्ये पतितः यः अकच्, सः अकच् सहितः तद्ग्रहणेन एव गृह्यते, नाम सर्व इति ग्रहणेन एव तस्य ग्रहणं भवति, नाम तस्य सर्वनामत्वं नापयाति, एवं खलु। सर्वनामत्वं नापयाति इति कृत्वा तन्मध्यपतितस्तद्ग्रहणेन गृह्यते इति न्यायाश्रयणेन तत्र सर्वनाम्नः वृत्तिमात्रे पुंवदभावः इत्यनेन पुंवदभावे सति सर्वकभार्यः इति प्रयोगः लभ्यते एव इत्यर्थः। एवं किल। अतः इदमपि एकम् उदाहरणं निर्मितम्। अग्रे कथयति सर्वप्रियः इति इतोपि उदाहरणं दत्तवान्। सर्वप्रिय इत्यादि इति मूले उक्तवान्। कथं तत्र सर्वा प्रिया यस्य, पूर्वं किम् उदाहरणं साधितम् अस्माभिः, सर्वकभार्यः, तस्य विग्रहः कथं, सर्विका भार्या यस्य, सर्वा भार्या यस्य इत्यर्थः। अधुना किं साध्यमानं वर्तते, सर्वप्रियः नाम सर्वा प्रिया यस्य सः सर्वप्रियः। अत्रापि सर्वनाम्नो वृत्तिमात्र समासवृत्तिः प्रकृते वर्तते इति कृत्वा सर्वनाम्नो वृत्तिमात्रे पुंवदभावः वक्तव्यः इत्यनेन तत्र वार्तिकेन तत्र पुंवदभावः भवति। सर्वा इत्यस्य सर्व इति श्रवणं भवति, अतः सर्वप्रियः इति सिद्ध्यति इत्यर्थः। अन्यपदार्थस्तु कश्चन पुरुषः अथवा पुंलिङ्गस्थः। अग्रे कथयति प्रियादिपर्युदासः रूपवती प्रियः इत्यादौ उपयुज्यते इति भावः। नाम तत्र अपूर्णी प्रियादिषु इत्युक्तं खलु, कुत्र स्त्रियाः पुंवदभाषित पुंसकादनुं स्त्रियामपूर्णी प्रियादिषु इति। तत्र प्रिया शब्दे परतः पुंवदभावः न भवति इति तत्र निषेधः उक्तः खलु। अतः सर्वा प्रिया यस्य इत्यत्रापि सर्वा इति शब्दस्य पुंवदभावनिषेधः कथं न चेत् तत्र कथयति प्रियादिपर्युदासः रूपवती प्रियः इत्यादौ उपयुज्यते, तत्र उपयुज्यते। परन्तु यत्र तु सर्वनामशब्दः वर्तते तत्र तु पुंवदभावः प्रियादिषु शब्देषु परतः अपि प्रवर्तते। तन्निषेधबाधः, सः निषेधः प्रकृते न प्रवर्तते। तत्र न प्रकृते नाम तत्र न प्रवर्तते यत्र सर्वनामशब्दः कश्चन तत्र पूर्वपदत्वेन अस्ति। अपि च शब्दस्य पूर्वपदत्वेन तत्र स्त्रीलिङ्गत्वात् सर्वनाम्नो वृत्तिमात्रे पुंवदभावः इत्यनेन तत्र पुंवदभावः भवत्येव स्यान्नाम तत्र प्रियादिगणं पठितः कश्चन शब्दः परतः। अतः
सर्वप्रिय इत्यादौ तु सर्वाप्रियायसे इति कृत्वा तत्र पुंवद्भाव निषेधशङ्का तु न कर्तव्या वार्तिकसामर्थ्यात् इत्यर्थः। एवञ्च सर्वनाम्नो वृत्तिमात्रे पुंवद्भावः इत्यस्य इमानि उदाहरणानि अत्र उदाहृतानि। अत्र अस्ति कश्चन विचारः इतोपि अवशिष्टः, तं विचारं वयम् अग्रिमपाठे पठिष्यामः। अद्य तावत् एतावदेव भवतु। भवतु मङ्गलम्। मुनित्रयम् नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयम् विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। शुभदिनम् च।